वातंसे कुचोन्नते कुङ्कुमरागशोणे पुण्ड्रेक्षुपाशाङ्कुशपुष्पबाणहस्ते नमस्ते जगदेकमातः देवदेवोत्तमे देवता सार्वभौमपीठाधिरूढे अखिलाण्डकोटिब्रह्माण्डनायिके अष्टावधानसेवारते अष्टावधानसेवामिमां श्रीगुरुष्पदजानिधे स्वर्गापवर्गदे देवी ऋग्वादिमुनिवन्दिते सर्गस्थितिलयाधारे दिग्वक्तानन्दकारिणी देवदेवोत्तमे देवता सार्वभौमे अखिलाण्डकोटिब्रह्माण्डनायिके ऋग्वेदप्रिये ऋग्वेदसेवामवधारय महादेवी सरस्वदेवाजेभिर्वाजिनी केवते यज्ञं मष्टुभ्य वसुः दोदयित्रे सुकृतानां वेदन्ते सुमतीनां यज्ञं दधे सरस्वते ओहर्णः सरस्वते प्रदयते केतुना यो विश्वाविराजते नागङ्गरिदासिनी बालीया नाट्याया सरस्वते इंद्राणी मत्स्वभूतये मृणानी स्वस्तये ओम स्वस्ति रजताचलशृङ्गस्थे अजेन्द्रादिसुरार्चिते सुजनानवरताराध्ये निजभक्तसुखप्रदे देवदेवोत्तमे देवता सार्वभौमपीठाधिरूढे अखिलाण्डकोटिब्रह्माण्डनायिके यजुर्वेदप्रिये यजुर्वेदसेवामवधारय महादेवी अग्निष्टद्विश्वं विश्वं तदग्निरग्निष्टद्विश्वं तद्विश्वं विश्वं तत्तद्विश्वमा विश्वं तत्तद्विश्वमा विश्वमा विश्वं विश्वमा प्रणाति प्रणात्या विश्वं विश्वमा प्रणाति प्रणाति प्रणात्या प्रणाति विद्वान् विद्वान् प्रणात्या प्रणाति विद्वान् प्रणाति विद्वान् विद्वान् प्रणाति प्रणाति विद्वान् येभिर्विद्वान् प्रणाति प्रणाति विद्वान् येभिः विद्वान् येभिर्विद्वान् विद्वान् येभिर्देवान् देवान् येभिर्विद्वान् विद्वान् येभिर्देवान् येभिर्देवान् देवान् येभिर्देवागं ऋतुभिर्देवान् येभिर्देवागं ऋतुभिः देवागं ऋतुभिर्देवान् देवागं ऋतुभिः कल्पयाति कल्पयात् ऋतुभिर्देवान् देवागं ऋतुभिः कल्पयाति ऋतुभिः कल्पयाति कल्पयात् ऋतुभिः कल्पयाति ऋतुभिरित्यतोभिः कल्पयातीति कल्पयाति सामगानप्रिये देवी सोमसूर्याग्निलोचने कामद्वेषणवामाङ्गी कामितार्थप्रदायिनी देवदेवोत्तमे देवता सार्वभौमपीठाधिरूढे अखिलाण्डकोटिब्रह्माण्डनायिके सामवेदप्रिये सामवेदसेवामवधारय महादेवी ॐ श्रीगुरुभ्यो नमः हरिः ॐ अग्नायाहि वीतये गृह्णानो गम्यदातये निगोता सत्सि बर्हिषि ॐ आदर्दारोत् समसृजो विखानि स्वामन्नावान् पद्मधानाङ्कराम्नाः महान्तामि त्रपर्वतं वियात्तः सृजाद्धारा
चारोत्सवसृजाः विखामि त्वमर्णवान् बद्धधानाङ्गरान्नाः माहान्तमिन्द्रपर्वतं वीयात्वा सृजाद्धाराः अवायद्धान वाया औहो वा यद्या वै धृता वा शातां हा वा ईडा शातं भूमिः उदा वा सीयुः हा वा ईडा न त्वावत्रिंसहस्रं सूर्या वा नो हा वा ईडा न जातम तरो वा गासी हा वा क्रीडा पावकानाईया सारास्वाती वाजेभिर्वादिनायवादी यज्ञां वाष्टु औहो वा धीरावसु ॐ सत् नतभक्तजनाधारे शतपत्रनिभानने शतानन्दार्चिते देवी रथाङ्गधरवन्दिते देवदेवोत्तमे देवता सार्वभौमपीठाधिरूढे अखिलाण्डकोटिब्रह्माण्डराजिके अथर्ववेदप्रिये अथर्ववेदसेवामवधारय महादेवी ॐ नो देवीरविष्ठज आपो भवन्तु पीतये संयोर्विस्रावन्तु नः ॐ आं ह्रीं ॐ ॐ नमः कृष्णवदने सिंहवदने महाभैरवी जलज्वालाजिह्वे कराळवदने प्रत्यङ्गिरे क्षरं ॐ नमो नारायणाय मणिसूर्यादित्यो सहस्रारहुम्पटे अवब्रह्मद्विषोजहि ॐ ह्रीं खें प्रें बह्वज्जालाजिह्वे करालवदने कालरात्रि प्रत्यङ्गिरे क्षौं श्रीं ह्रीं नमस्तुभ्यं हनहन मां रक्ष रक्ष मम शत्रून् भक्षय भक्षय हुं पट् स्वाहा ॐ श्रीं ह्रीं ॐ नमः कृष्णवदने सहस्रनयने सहस्रवदने कालरात्रि प्रत्यङ्गिरे परसौख्य परकर्म विध्वंसिनि परमन्त्रोत्सादिनि सर्वभूतदमनि सर्वदेहान् बन्धबन्ध सर्वविघ्नान् छिन्दि छिन्दि क्षोभय क्षोभय परतन्त्राणि स्फोटय स्फोटय सर्वशङ्कलान् त्रोटय त्रोटय जलज्वालाजिह्वे करालवदने प्रत्यङ्गिरे ह्रीं नमः तां तर्पयं तेनो राजः क्रूरां हृद्यां वधूमेव तां ब्रह्मणापानिर्मुक्तः प्रत्यकर्तारामच्युतो ज्वलज्वालाजिह्वे कराळवन्त्रे प्रत्यङ्गिरे क्षं ह्रीं पट् अथर्वणभद्रकाल्यै नमः ॐ षष्ठी सुत्रामानुतपादाब्जे गोत्रराजप्रियात्मजे शास्त्रप्रिये महादेवी नेत्रत्रय विराजिते देवदेवोत्तमे देवता सार्वभौमपीठाधिरूढे अखिलाण्डकोटिब्रह्माण्डनायिके शास्त्रप्रिये शास्त्रसेवामवधारय महादेवी सरस्वतीं देवीं शुद्धाङ्गज्ञाङ्कराम्यहं पाणिनीयप्रवेशाय सिद्धान्तकौमुदी
ऋग्वेदः यजुर्वेदः सामवेदः अथर्ववेदः इति चत्वारो वेदाः तेषां वेदानाम् अर्थावगमनं सुकरं भवेदिति षडङ्गानि रचितानि मनीषिभिः तेषां वेदाङ्गानि अथवा षडङ्गानि इति व्यवहारः लोके अस्ति शिक्षा व्याकरणं छन्दः निरुक्तं ज्योतिषं तथा कल्पश्चेति षडङ्गानि वेदस्याहुर्मनीषिणः इति प्रथमं तावत् शिक्षाशास्त्रं वेदानाम् उच्चारणं कथं भवेदिति उच्चारणं यत् बोधयति तत् शिक्षाशास्त्रमिति प्रसिद्धं व्याकरणं प्रकृतिप्रत्ययविवेचनं शास्त्रं व्याकरणं वेदानाम् अथवा वैदिकानां पदानां स्वरूपं किम् इति कथयितुं प्रवृत्तं व्याकरणं शास्त्रं छन्दश्शास्त्रं वेदमन्त्राः कस्मिन् छन्दसि निबद्धाः के मन्त्राः कस्मिन् छन्दसि निबद्धाः सन्तः उच्चारणे प्रवृत्ताः इति बोधयितुं छन्दश्शास्त्रं प्रवृत्तं निरुक्तं वैदिकानां पदानां स्वरूपं किं तेषां पदानां मूलं किम् उत्पत्तिः कथम् इति बोधयितुं निरुक्तं शास्त्रं प्रवृत्तं ज्योतिषं शास्त्रम् अथवा ज्योतिषशास्त्रं ज्योतिषां गतिं बोधयितुं प्रवृत्तम् अथवा नक्षत्रताराणां कालगतिं बोधयितुं प्रवृत्तं ज्योतिषं शास्त्रम् अथवा वेदमन्त्राणां विनियोगः कस्मिन् काले प्रयोक्तव्याः इति बोधयितुं च ज्योतिषं शास्त्रं प्रवृत्तं कल्पशास्त्रं वेदमन्त्राः कस्मिन् कर्मणि प्रयोक्तव्याः इति गृहीय धर्मीय कर्मसु ये ये मन्त्राः प्रयोक्तव्याः इति बोधयितुं तत्र प्रवृत्तं शास्त्रं कल्पशास्त्रम् एवं तत्र वेदानाम् अर्थावगमनार्थम् एतानि षडङ्गानि प्रवृत्तानि शिक्षादिशास्त्राणि तत्र तावत् इदानीं व्याकरणविषये यत्किञ्चित् सूत्रं स्वीकृत्य वक्तुकामः व्याकरणशास्त्रं तत्र व्याकरणपरिज्ञानार्थं पाणिनिना बहूनि सूत्राणि विरचितानि तत्र अष्टाध्यायाः अथवा अष्टाध्यायी इति अष्टभिः अध्यायैः संवलितम् एकं शास्त्रं वर्तते तत् सूत्रं तत्र अष्टाध्यायी सूत्रे इकोयणचि इति एकं सूत्रमस्ति यण्सन्धिप्रकरणे विद्यमानं सूत्रं तस्य सूत्रस्य विवरणं यथामति प्रवक्ष्ये इकोयणचि इकः यण् अचि इति द्विपदात्मकं सूत्रं तस्य वृत्तिः एवमस्ति इकस्थाने यण् स्यात् अचि संहितायां विषये इति इकः तत्र इक् इति प्रत्याहारः इक् इति प्रत्याहारे चत्वारः वर्णाः अन्तर्भूताः सन्ति इकारः उकारः ऋकारः लृकारः इति चत्वारो वर्णाः इकः इति षष्ठीविभक्तिः प्रयुक्तं तत्र एवञ्च षष्ठीविभक्तिः यत्र सूत्रेषु प्रयुज्यते तत्र तस्य स्थाने इति अर्थः कर्तव्यः इति एकं वचनम् अस्ति तस्मात् कारणात् षष्ठीस्थाने योगा इति सूत्रात् स्थाने इति पदम् अपगृह्य इकोयणचि इति सूत्रे स्थापितम् एवञ्च इकः स्थाने इति प्रयुक्तम् एवञ्च इकार उकार ऋकार लृकाराणां स्थाने यण् स्यात् यण् इत्युक्ते अयं प्रत्याहारः तस्मिन् प्रत्याहारे यकारः रेफः वकारः लकारः एवं चत्वारः वर्णाः अत्र सन्ति यण् स्यात् यत्र सूत्रेषु प्रथमान्तं पदं भवति तदा सः आदेशः इति ज्ञेयम् एवञ्च यण् आदेशः भवति इत्यर्थः अचि अच् इत्युक्ते स्वराः अकारः इकारः उकारः ऋकारः लृकारः
ऋकारः